ओम श्री गणपति जयति। ओम अश्र श्रीनवार्ण मंत्रस्या ब्रह्म विष्णु रुद्राश्या गायत्री गणुष्टुप छंदांशी श्री महाकाली महालक्ष्मी महासरस्वती देवता एं बीजं ह्रीं शक्ति क्लीं कीलकं श्री महाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे जपे पाठे विनियोगः। ब्रह्म विष्णु रुद्रशिभ्यो नमः शिरसि गायत्री गणुष्टुप छंदेभ्यो नमः मुखे महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः हृदये एं बीजाय नमः गुह्ये ह्रीं शक्तये नमः पादयो क्लीं कीलकाय नमः नाभौ ऐं ह्रीं क्लीं चामुण्डाय विच्चे इति मूलेन करो संशोध्या। ओम ऐं अगुष्ठाभ्यां नमः। ओम ह्रीं तर्जनीभ्यां नमः। ओम क्लीं मध्यमाभ्यां नमः। ओम चामुण्डायै अनामिकाभ्यां नमः। ओम विच्चे कनिष्ठकाभ्यां नमः। ओम ऐं ह्रीं क्लीं चामुण्डायै विच्चे करतलकर्पष्ठाभ्यां नमः। ओम ऐं हृदयाय नमः। ओम ह्रीं शेषे स्वाहा। ओम क्लीं शिखाय वसट। ओम चामुण्डाय कवचाय हुम। ओम विच्चे नेत्रत्याय वौषट। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे अस्त्राय फट। ओम ऐं नमः शिखायाम। ओम ह्रीं नमः दक्षिणनेत्रे। ओम क्लीं नमः वामनेत्रे। ओम चाम नमः दक्षिणकर्णे। ओम नमः वामकर्णे। ओम डाम नमः दक्षिणनासापुटे। ओम ऐं नमः वामनासापुटे। ओम विं नमः मुखे। ओम चे नमः गुह्ये हस्तौ प्रक्षाल्यः। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ओम ह्रीं क्लीं चामुण्डाय विच्चे। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे। ओम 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 ऐं प्राच्ये नमः। ओम ऐं आग्नेये नमः। ओम ह्रीं दक्षिणाय नमः। ओम ह्रीं नेत्यै नमः। ओम क्लीं प्रतीच्यै नमः। ओम क्लीं वायव्ये नमः। ओम चामुण्डाय उदिच्यै नमः। ओम चामुण्डाय ईशान्ये नमः। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे ऊर्ध्वाय नमः। ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे भूम्ये नमः। ध्यानम् खड्गं चक्रगदेषु चापि परिघान् शूलं भुसुण्डीं शिरा शङ्खं सन्दधतीं करश्रीनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमाश्यपाददशकां शेवे महाकालिकां यामस्तौष्वपतौ हरौ कमलजौ हन्तुं मधुं कैटभम् अक्षशुक्परुषुं गदेषु कुलिसं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनां शूलं पाशसुदर्शने च ददति हस्ते प्रसन्नाननां शेवे सैर्भमर्दने मिहिमः लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकं हस्ताब्जैर्दधतीं घनान्तविलसत्सीतांस्तुल्यप्रभां गौरी देहिसमुद्भवां त्रिजगता माधारभूतां महा पूर्वामत्र सरस्वती मनुभजे शुम्भादिदेत्यार्दिनीम् ओम ह्रीं अक्षिमालिकायै नमः। ओम मां माले महामाये सर्वशक्तिस्वरूपिणी चतुर्वर्गस्त्वयि नस्मत्तस्मान् मे सिद्धिदा भव अभिघ्नं कुरु माले त्वं गृह्णामि दक्षिणे करे जपकाले च सिद्ध्यर्थं प्रसीद मम सिद्धये। ओम अक्षमालाधिपतये सुसिद्धिं देहि देहि सर्वमन्तार्थ साधिनि साधय साधय सर्वसिद्धिं परिकल्पय परिकल्पय मे स्वाहा। ओम गुह्याति गुह्य गोप्तित्वं ग्रहाणामश्कृतं जपं सिद्धिर्भवतु मे देवी तत्प्रसादान् महेश्वरी। ओम प्रथम मध्यमोत्तरचित्राणां ब्रह्म विष्णु रुद्रार्ष्यः श्री महाकाली महालक्ष्मी महासरस्वत्यो देवता गायत्री गणुष्टुप छन्दांसि नंदा शाकंभरी भीमा शक्तया रक्तदंतका दुर्गा भ्रामर्यो बीजानि अग्नि वायु सूर्यास्तत्वानि ऋग्यजुषामि वेदा ध्यानानि सकल कामना सिद्धये श्री महाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थे जपे पाठे विनियोगः। ओम खड्गने शून्यघोरा गदनी चक्नी तथा शंखनी चापनिवाणा शुंडी प्रकायुधा अंगुष्ठाभ्यां नमः शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके घंटा शुनेन नपाहि चापज्ञानि शुनेन च तर्जनीभ्यां नमः प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्षोरक्षणे ब्राह्मणेनात्मशूलस्या उत्तरस्यां तथेश्वरी मध्यमाभ्यां नमः सौम्यानि यानि रूपाणि त्रैलोक्ये वचन्ति ते यानि चात्यर्थे घोराणि ते रक्षास्मास्तथा भूमम् अनामिकाभ्यां नमः खड्गशूलगदादीनि यानि चात्राणि त्र्यम्बिके करपल्लव संघिनि तैरस्मान् रक्ष सर्वता कनिष्ठकाभ्यां नमः सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयविस्त्राहिनो देवी दुर्गे देवी नमोस्तुते करतलकर्पष्टाभ्यां नमः खड्गनी शून्य घोरा गदनी चक्नी तथा शंखनी चापनी वाणवशुंडी प्रकायदां हृदयाय नमः शूलेन पाहिनो देवी पाहि खड्गेन चाम्बिके घंटा सुनेन नापाहि चावज्ञानि सुने च शिरसे स्वाहा प्राच्यां रक्ष इच्छां च चण्डिके रक्षरक्षणे ब्राह्मणेनात्मशूलस्यां उत्तरस्यां तथेश्वरी शिखायै वसटों श्याम्यानि यानि रूपाणि तैर्लोक्ये विचन्ति ते यानि चात्यर्थे घोराणि तै रक्षास्मास्तथा भूमम् कवचाय हुम खड्गशीलगदादीनि यानि चाष्णानि त्र्यम्बिके करपल्लव संघीनि तैरस्मान् रक्ष सर्वथा यत्रात्राय वसटों सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयविस्त्राय देवी दुर्गे देवी नमोस्तुते स्त्राय फट ध्यानं विद्युद्दामश्म प्रभां मृगपते स्कन्धस्थितां भीषणां
कन्याभिकरवालकेटवलसदस्ताविरासेविताम् हस्तै चक्रगदासिकेटिविसिकां चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। ओं दुम दुर्गायै नमः। प्रथमोऽश्वः प्रथम चरितस्य ब्रह्मर्षि महाकाली देवता गायत्री छंदा नंदा शक्ति रक्तदंतिका बीजं बीजम अग्निस्तत्वं ऋग्वेद स्वरूपं श्री महाकाली प्रीत्यर्थे प्रथम चरित्र पाठे विनियोगः। ध्यानं खड्गं चक्रगदेषु चापरिकां शूलं शुण्डीं शिरा शंखं सन्दधतीं करश्रीनयनां सर्वाङ्गभूषावृतां नीलस्मद्युतिमाशुपाददशकां शेवे महाकालिकां यामस्तौ शुपते हरौ कमलजौ हन्तुं मधुं कैटवम्। ओं नमश्चण्डिकायै। ओम एं मार्कण्डेय उवाच शावर्षि शूरतनयो यो मनो कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद्गतो मम महामायानुभावेन यथा मनमन्तराधिपा शा बभूव महाभागा सावर्षस्तनयोरवे स्वारोचिषन्तरे पूर्वं चैत्रवंशसमुद्भवा श्रुतो नाम राजाभूत् समस्ते चिटिमण्डले तस्य पालिता सम्यक् प्रजापुत्रौ निबोर्षान् बभूव शत्रभूपा कोला विध्वंसनस्तदा तस्य तैर्भवद्युद्धः मतिप्रबलदण्डिना यूनेरपि स तैरुद्धे कोला विध्वंसी वर्जिता तथा सुपरमायातो निजदेशाधिपोऽभवत् आक्रान्ताशा महाभागस्तैस्तदा प्रबलार्वे अमात्यैर्बलिभिर्दुष्टे दुर्बलस्य दुरात्मभिः कोशो बलं च प्रथम तत्रापि शुक्रे तथा ततो मृगव्याजेन हस्तस्वामिष भूपति एकाकी है मारुह्य जगाम गहनं वनं स तत्राश्रम भद्राक्षि द्विजवर्षस्य मेधसा प्रशान्तस्वापदाकीर्ण मुनिशिष्योपशोभितम् तस्थौ कञ्चिस्य कालञ्च मुनिनाथेन सत्कथा यतश्चेतश्च वितरस्तस्मुनि मुनिवराश्रमे शोचिन्तयत्तदात्रा मत्वा कृष्णचेतना मत्पूर्वे पालितं पूर्वं मया हीनं पुरं हि तत् मद्वृत्तैस्तैर्सद्वृत्तैर्धर्मतः पाल्यतेन वा न जाने प्रधानो मे शूरहस्ति सदा मदा मम वैरिव संयता कानुभोगानुक्लप्स्यते ये ममानुगता नित्यं प्रसादधन भोजने अनुवृत्तिं ध्रुवं तेभ्यः कुर्वन्त्यन्यमहि व्रताम् अशम्यग्व्यशीलेस्ते कुर्वद्भिषत्यं व्यं सञ्चिता शोचि दुःखेन क्षयं कोशो गमिष्यति एतच्चान्यच्च सततं चिन्तयामास पार्थिवा तत्र विप्राशमाभ्यासे वैश्वमेकं ततः सा पृष्ठस्तेन कस्त्वं वो हेतुश्चागमनेत्रका सशोकैव कस्मात् त्वं दुर्मना इव लक्ष्यसे इत्याकर्णवतस्तस्य भूपते प्रणयोदितं प्रत्युवाच स्तम्भिष्य प्रश्रयावनतो नृपं वैश्योवाच क्षमाधरनां वैश्योः मुत्पन्नो धनिनां कुले पुत्रदारे निरतश्च धनलोभात् साधुभिः विहीनस्य धननिर्धारे पुत्रदाराय मे धनं वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः सोऽहं न वैन्मि पुत्राणां कुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां च संस्थिता किन्नु तेषां गृहे क्षेममक्षेमं कुनुषां प्रथमं कथं ते कुनु सद्वृत्ता दुर्वृत्ता किं निमेषुता राजोवाच एनस्तो भवाल्योब्धे पुत्रदारादिभिर्धने तेषु किं भवता स्नेहमनुवदनाभिमानसं वैश्योवाच एवमेतद्यदाप्राह भवानस्मद्गतं वच किं करोमि न वदनामि मम निष्ठुरतां मना यैः सन्त्यज्य पुत्रस्नेहं धनलुब्धे निराकृता पतिस्वजन हार्दं च हार्दिते शेष्विमे मना केमेतन्नाभिजानापि जानन्नपि महामते यत्वयं प्रवणं चित्तं विगुणेष्वबन्धुषु तेषां कृतिं निश्वासो दोर्मनस्य न जायते करोमि किं येन मनस्तेषु प्रीतिषु निष्ठरं मार्कण्डेय उवाच ततस्तौ सहितो विप्रं तं मुनि समप्रस्थितो समर्दिनां वैश्यौषौ स च पार्थिवसत्तमा कृत्वा तुतौ यथान्यायं यथार्हं तेन संविदम् उपविष्टो कथा कांश्चित् चक्रतुर्वैश्य पार्थिवो राजोवाच भगवन् स्वामहं प्रष्टुमिच्छाम्येकं वतस्वतत् दुःखाय मे मनसा स्वचित्तायत्यतावना मत्पुमृगतराजस्य राजाङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमे तन्मुनिषत्तमा अयं च निकृता पुत्रैर्दारिवृत्तैस्तथोज्जिता स्वजनेन सन्तक्तस्तेषु हार्दि तथाप्यपि एवमे स तथाहं च द्वावप्यन्त्यत दुःखितौ दृष्टदोषेऽपि विषेकमत्वा कृष्णमानसौ तत्कमेतन्महाभागा यन्मोहो ज्ञानिनोरपि भवास्य च भवत्येष विवेकानन्दस्य मूढचा ऋषिरुवाच ज्ञानमस्तिशमस्तस्य जन्त्योर्विषयगोचरे विषयश्च महाभागा याति चैवं पृथक् पृथक् दिवान्द्या प्राणिनः केचिद्राणावन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टया ज्ञानिनो मनुजा सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादया ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यतथो वयो ज्ञानेऽपि सति पश्येतान् पतङ्गाञ्चान् वचञ्चुषो खण्मोक्षान्तरान्मोहात् पीडमानिमुक्षुधा मानुषा मनुजभ्यागा शाविलाशाश्रुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि मम तावर्ते मोहगर्ते निपातिता महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयाकार्यो योगनिद्रा जगत्पते महामाया हरश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती सा बलादाकृष्टमोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगदेजच्चराचरं शैषा प्रसन्नावर्ता नृणां भवति मुक्तये सा विद्या परमा भुक्तेर्हेतुभूता सनातनी संसारबन्धुहेतुश्च शैव सर्वेश्वरेश्वरी राजोवाच भगवन्काशा देवी महामायेत्यां भवान् ब्रवीत कथमुत्पन्ना शाकर्मास्याश्च किं द्विजा यत् प्रभावा
प्रत्यक्षा च सा देवी यस्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बरा दृष्टुवाच नित्यविषया जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समत्पत्तिर्बहुधां श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेसि तदा लोकेशः नित्याप्यभिधीयते योगनिद्रां यदा विष्णु जगत्येकार्णवीकृते आस्तिरशेषमभिजत् कल्पान्ते भगवान् प्रभुः तथा द्वाविशरो घोरो विख्यातो मधुकैटभो विष्णुकल्लमणोद्भूतो हन्तुं ब्रह्माण्डमुद्यतौ शनाभिकमले विष्णु स्तुतो ब्रह्मा प्रजापति दृष्ट्वा ताविशरोचोग्रो प्रसुप्तं च जनार्दनं तुष्टावयोग निद्रां तामेकाग्रहृदस्थिता प्रबोधनाताय हरेर्हरिनेत्रकलाय कृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां तेजसा प्रभो ब्रह्मोवाच त्वं स्वाहा त्वं स्वधा त्वं हि वसत्काराशुरात्मिका शुधा त्वमक्षरे नित्रे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्यावशेषता त्वमेव संध्या सावित्री त्वं देवी जन्नी परा त्वयि तद्धार्यते विश्वं त्वयि तत्सज्जते जगत् त्वयि तत्पाल्यते देवी त्वमस्यन्ते च सर्वदा विशिष्टौ सृष्टु रूपा त्वं स्थितिरूपा च पाणिने तथा संगति रूपान्ते जगतोष्य जगन्मने महाविद्या महामाया महामेधा महास्मृति महामोया च भविधि महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभावनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीस्त्वमीश्वरी त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्ति शान्तिरेव च खड्गनी शूलिनी घोड़ा गदनी चक्नी तथा शंखनी चापनी वाणा शुंडी प्रगायुधा सौम्या सौम्यतरा शेषा सौम्यभ्यस्थिति सुंदरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् क्वचिद्वस्तु सत्सद्वाखिलात्मिके तस्य सर्वस्यासक्ति शात्वं किं स्तूयते यशे तदा यया त्वया जगत्सृष्टा जगत्पात्यत्यो जगत् शोपि निद्रावशमनीता कस्त्वं स्तुतुमीश्वर विष्णु शरीर ग्रहण महिम ईशान एव चाकारितास्ते ततो तस्वां काष्ठो तुम शक्तिमान भवेत् सा त्वं स्त्वं प्रभावेश्वरुदारेर्देवी संस्कृता मोह्येतो दुराधर्षा वसुरो मधुकैटभो प्रबोधं च जगस्वामी नियतामच्युतो लघुबोधचक्रियतामस्य हन्तुमेतो महासुरो ऋसरुवाच एवं स्तुता तदा देवी तामशी तत्र वेदशा विष्णु प्रबोधनार्थाय निहन्तु मधुकैटभो नेत्रास्य नाशिका बाहु हृदयव्यस्तथोरशा निर्गम्यः दर्शने तस्थो ब्रह्मणो व्यक्तजन्मना उतस्तौ तो जगन्नाथस्तया मुक्तो जनार्दना एकाणवेशयनात्तथा सादर्शे च तौ मधुकैटभो दुरात्मानं वति वीर्यपराक्रमौ रोदरक्ते क्षणावन्तुं ब्रह्माणं जनितोद्यमे समुत्थाय तस्ताभ्यां युयुधे भगवान् हरे पंचवर्षसहस्राणि बाहुप्रहरणो विभूता व्यप्यति बलवन्मत्तो महामाया विमोहितौ उक्तवन्तो वरोस्मत्तो ब्रियतामिति केशवं श्रीभगवानुवाच भवेता मध्यमे तुष्टो मम मध्या भुवा वैकमन्येन वरेणात्र एतावद्धिवृतं मम ऋषुवाच वञ्चिताभ्यामिति तदा शर्वमापो मयं जगता विलोकिताभ्यां गतितो भगवान् कमलेक्षणा आवां जहिम्नेत्रोर्वी सलिलेन परिप्लुता ऋषुवाच तथेत्युक्ता भगवता शङ्खचक्रगदावृता कृत्वा चक्रेण विच्छिन्ने जगने शीर्षैतयो एवमेषाश्मुत्पन्ना ब्रह्मणा संस्तत् स्वयं प्रभावमस्य देवास्तु भूयाशृणु वदामि ते ऐं ओम ओम स्वस्ति श्रीमार्कण्डेयपुराणे श्रावणिके मन्वन्ते देवी महात्म्यां प्रथमो शिवस्य दुर्गार्पणमस्तु द्वितीयोश्यभावं दुं दुर्गायै नमः मध्यं चरितस्य विष्णुर्षिः महालक्ष्मीर्देवता उष्णिक् छन्दः शाकम्भरी शक्तिः दुर्गाबीजं वायुस्तत्त्वं यजुर्वेदस्वरूपं श्रीमहालक्ष्मी प्रीत्यर्थं मध्यं चरित्र पाठे विनियोगः ध्यानम् अक्षरशक्वरशुङ्गदेषु कुलिसं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुरावाजनं शूलं पाशसुदर्शने च दततीं हस्तैः प्रसन्नाननां सेवे शैरभमर्दनीमिमहां लक्ष्मीं सरोजस्थिताम् ओम ह्रीं ऋसुवाच देवासुर मबुद्विद्यं पूर्णमब्दशतं पुरा महिषेश्वराणामधिपे देवानां च पुरन्दरे तत्रासुरैर्महावीर्ये देवसैन्यं पराजितं जित्वा च सकलान् देवा निद्रो भून्महिषासुरा तथा पराजिता देव्या पद्मयोनिं प्रजापतिं पुरस्कृत्य गतास्तत्र गणेशगरुडध्वजौ यथा व्रतं तयोस्तद्वा महिषासुरचेष्टितं तद्दशा कथयामाशुर्देवाभिः भवविस्तरं सूर्येन्द्राग्निलेन्द्राणां यमस्य वरुणस्य च अन्येषां चाधिकारांशः स्वयमेवावितिष्ठति स्वर्गान् निराकृतात् सर्वे तेन देवगणा भुवि विचरन्ति यथा मर्त्या महिषेण दुरात्मना एतद्वा कथितं सर्वं ममरारिविचेष्टितं शरणं वा प्रपन्नाश्मो वदस्तस्य वचन्त्याम् इत्यं निशम्य देवानां वचांसि मधुसूदना चकावरकोपं सम्मुष्य भ्रुकुटिकुटिला ननौ ततोति कूपपूर्णस्य चक्रणो वदना तथा निष्क्राममहत्तेजो ब्रह्मणा शङ्करस्य च अन्येषां चैव देवानां शक्रादीनां शरीरता निर्गतं शुमहत्तेजस् तच्चैक्यं समगच्छता अतीव तेजसा कूटं ज्वलन्तमिव पर्वतं ददृशुस्ते सुरास्तत्र ज्वालाव्याप्त दिगन्तरम् अतुलं तत् तेजः सर्वदेव शरीरजम् एकस्तं तद्गुणारि व्याप्त लोकत्रयं तुषा यदवुच्छां भवं तेजस्तेना जातयतन्मुखं याम्येन चा भवन केशा बाहवो विष्णुतेजसा
सौम्येन स्तनयोर्युग्मं मध्यं चेन्द्रेण चाभवत् वारुणेन च जङ्घोरुन्तं वस्तेजसा भुवा ब्रह्मणस्तेजसा पादौ तदङ्गुल्योर्कतेजसा वसूनां चाकराङ्गुल्या कौवीरेण च नासिका तस्यास्तु सदन्ता शम्भूता प्राजापत्येन तेजसा नयनत्रितयं जज्ञे तथा पावकचेतसा भ्रवौ च सन्देयोस्तेजा श्रवणावनिलस्य चान्यसां चैव देवानां समवस्तेजसा शिवा तथा समस्तदेवानां तेजो राशि समद्भवां तां लोकमुदं प्रापुरमरामयि शार्दिता शूलं शूलादु निष्कृष्य ददौ तस्यै पिनाकधकधश्चक्रं च दत्तमानुकृष्णा समुत्पाद्य स्वचक्रता शङ्खं च वरुणाशक्तिं ददौ तस्यै हुतासना मारुतो दत्तवाश्यापं बाणपूणे ततः शुधि वज्रमिन्द्रः शमुत्पाद्य कुशलादमराधिपा ददौ तस्यै सहस्राक्षो घण्टा मेरावतात् गजात् गालदण्ड्याद्यमौदण्डं पाशं चामुपतिर्ददौ प्रजापतिश्चाक्षिमालां ददौ ब्रह्माकमण्डलो समस्तरोमकूपेषु निरजश्मीन्द्राव दिवाकरा कालश्चादत्तवान् खड्गं तस्याचर्म च निर्मलं क्षीरोदश्चामलं हारमजरेता च तथाम्बरे चूर्णामणिं तथा दिव्यं कुण्डले कटकानि च अर्धचन्द्रं तथा शुभ्रं केयूरानुसर्वबाहुषु नूपुरो बिम्बलो तद्वद् ग्रेवेकमनुत्तमम् अङ्गुलीकरत्नानि शमस्ताश्वलिङ्गु स्वाङ्गुलीषु च विश्वकर्मा ददौ तस्यै परशुं चाति निर्मलम् अस्ताण्यनेकरूपाणि तथा भेद्यं च दंसनम् अम्नालं पङ्कजाम्मालस्रश्चुरपि चापरम् अतदज्जलधस्तस्य पङ्कजं चातिशोभनं हिम्बानवाहनं सिंहं रत्नानि विविधानि च ददापि शून्यं सूर्यापानपात्रं धनादिपा शेषश्च सर्वनागेषु महामाणि विभूषितं नागहारं ददौ तस्यै धत्त्या पृथ्वीमिमाम् अन्यैरपि सुरैर्देवी भूषणैरायुधैस्तथा शम्मानितान्नादोच्चे साष्टाहासं मुहुर्मुहुः तस्यानादेन घोरेण कृष्णमापूरितिं नवा अमायताति महता प्रतिशब्दो महानुभूत चक्षुभुः सकलालोका समुद्राश्च पुरे चचाल वसुधा चेरु सकलाश्च महीधरा जयति देवाश्च मुदा तामु चोषिङ्गवाहिनीं तुष्टुपुर्मनैश्यानां भक्ति नम्रात्ममूर्तया दृष्ट्वा समस्तं संक्षुब्धं त्रैलोक्यममरारया सन्नद्धाकृ सैन्यास्ते समतस्तु रुदायुधा आकमेतदिति क्रोधाधा भाष्य महिषासुरा आकिमेतदिति क्रोधादा भाष्य महिषासुरा अभ्यधावत तं शब्द मशेषैरसुरैर्वृता तत्सा ददर्श ततो देवी व्याप्तलोकत्रयां तुषा पादाक्रान्ता नतभुवं क्रीटोल्लिखिताम्बरां शोभिता शेषपातालां धनुर्ज्ञानिश्वनेन तां दिशो भुजसहस्रेण शमन्ताद्व्याप्तसंस्थितां ततः प्रववृते युध्यं तया देव्या सुरद्विश्वां सहस्रार्षैर्बहुधा मुक्ते राधेपित दिगन्तरम् महिषासुरसेनानिश्चिक्षुराख्यो महासुरा योधे चामृष्यान्यश्चतुरङ्गबलान्विता रथानाम्युते षड्भिरुद्राख्यो महासुरा अयुध्यतायुतानां च सहस्रेण महानुपञ्चाशद्भिश्च नियुते ऋषिलोमा महासुरायुतानां च तेषड्भिर्वास्फलयोधेरण्यगजवाजिसहस्रोगैरण्यकै परिवारिता वृतो रथानां कोट्या च युद्धे तस्मिन् युद्धे बिडालाख्योतानां च पञ्चाशद्भिर्तायुते योधसंयुगे तत्र रथानां परिवारिता अन्ये च तत्रायुतशो रथनागैर्हैर्वृता योधौ संयुगे देव्या सह तत्र महासुरा कोटिसहस्रेषु रथानां दतीनां तथा हयानां च व्रतो युद्धे तत्र भून्महिषासुरा तोमरैर्भिन्दिपालैश्च शक्ति परमुश्लैस्तथा योधा संयुगे देव्या खड्गे परसुपट्टिसे केचित् चिक्षुषि शक्ति केचित् पाशांस्तथा परे देवी खड्गप्रहारेस्तु तेतां हन्तुं प्रचक्रमो सापि देवी तस्थानि शस्त्राण्यस्त्राणि चण्डिकालीले एव प्रचिच्छेदा निजसहस्राश्रवर्षणि अना यस्तानना देवी स्तूयमाना सरसिवी मुमुचासुरदेहेषु शस्त्राण्यस्त्राणि चेश्वरी सोऽपि कृतो धुसृतो देव्या वाहनकेसरी चचारासुर सैन्येषु वनेषु विभूतासना निस्वाशान् मुमुचोयाश्च युद्धमाना रणेमिकाता एव सद्य सम्भूता गणा शतसहस्रसा युधस्ते परशुर्बिन्दुपालासि पट्टसे नाशयन्तो सुरगणा देवी शक्तिविभिन्निता वाद्यान् पटहान् गणा शङ्का तथा परे मदङ्गास्तेवान्ये तस्मिन् युद्धमौषवे ततो देवी त्रिशूलेन गदया शक्ति विष्टवी खड्गादिभिश्च सत्सो निजगान महासुरान् पातयामास शैवान्यान् घण्टासुन विमोहित्यान् असुरान् भुवि पाशेन बद्ध्वा चान्यान् कर्षयत् केचित् दुदा तथा तीक्ष्णे खड्गपातैस्तथा परे विपोथितान् पेतेन गदया भुविशेरते विमुष्य केचित् दुर्द्रं मुसलेन वशं हता केचिन् पतिता भूमौ भिन्ना शूलेन वक्षसि निरन्तरा सरौघेण कृता केचि दृढाजरेशेनानुकारिणा प्राणान् मुमुचुश्री दशार्दना केशांश्चित् वायवच्छिन्नाश्चिन्नग्रीवांस्तथा परेस्त्रांसि पेतुरन्येषा मध्ये वितारिता विच्छिन्न जंगास्त्वरे पेतुर्वामासुरा एकभावक्षि चरणा केचित् देवाद्या कृता चिन्नेऽपि चान्ये सरसि पतिता पुनरुत्थिता कबन्धायोर्धुर्देव्या गृहीत अपरमायुधा न निर्तुश्चापरे तत्र युद्धे तूर्यलयाश्रिता कबन्धाश्छिन्न शिरसा खड्गपाणिर्दश्यता तृष्टतृष्टेति भासन्तो देवी मन्ये महासुरा पातितेरतनागेश्वरसुरेश्य वसुन्धरा अगम्याशा भवत्तत्र यत्र भूष्यमहारणा सोणितौगा महानद्या सद्यस्तत्र प्रशुश्रुभो मध्ये चासुर सैन्यस्या वाराणासुरबाजिनां क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्यक्षेमे तावन् तरणदारु महाचयं स च सिंहो महानादा मुत्सृजन्धुतकेशरा शरीरेभ्यो मरारिणा मशूनिभिः विचिन्वति देव्या गणेशचितैस्तत्र कृतं युद्धं महासुरै यथेषां तु सुरदेवा पुष्पवृष्टिमुचो देवी ओम ओम स्वस्ति श्रीमार्कण्डे पुराणे सामणिक मनुमति देवी मातृतिशव श्री दुर्गार्पणमस्तु ओम दुम दुर्गाय नमः तिथ्योशवः ध्यानम् उद्यद्भानुषहस्रकान्तिमरुणक्षोमां शिरो मालिकां रक्तालिप्तपयोधरां जपभटिं विद्यामवेतिं वरं
हस्ताब्जैर्दधतीं त्रिनेत्रविलसद्वक्तारविन्दश्रियं देवीं बद्धहिमांशुरत्नमुक्तां वन्देरविन्दस्थिताम्। ओम ऋषुर्वाचा निहन्यमानं तस्यन्यं बबलोके महासुरा सेना निश्चक्षुरा कोपाध्ययो योद्युमताम्बिकां सा देवीं सर्वर्षेण भवर्ष समरेश्वरा यथा मेरुग्रेशंगम तोये वर्षेण तो यदा तस्य चित्वा ततो देवी लीले यवशरोत्करान् जगान तुनगान्वाणिर्यन्तारं च विभाजिनां च चेजिता धनुषद्यो ध्वजं चाति समुच्चितं विव्याध चैव गात्रेषु छिन्न धनवानमा सुखे सच्चिन्न धनमा भरतो हताशो हतसारथि अभ्यधावत ताम देवी खड्ग चर्म धरोशुरा सिंह माहात्म्य खड्गेन तीक्ष्ण धारेण मूर्धनि आज घान भुजे शव्ये देवी मप्यति वेगवान् तस्या खड्गो भुजं प्राप्य प्रपाल नृपनन्दना ततो जग्रा शूलं चा कोपादुरलोचना चिक्षेपता तस्तस्तु भद्रकाल्या महासुरा जाज्वल्यमानं तेजोभि रविबिम्बमिवाम्बरात् दृष्ट्वा तदा पतच्छूलं देवी शूलं मुञ्चता तच्छूलं शतधातेन नीतं स च महासुरा तसे हते तस्मिन् महावीर्ये महिषस्य चमूपतो आजिगां गजारूढश्चामराश्रितशार्दना सोऽपि शक्तिं मुमुचाता देव्यास्ताममिकातुतं हुंकाराभियतां भूमौ पातयमासनस्प्रभां भग्नां शक्तिं निप्ततां दृष्ट्वा क्रोधसमन्विता चिक्षेप चामराशूलं बाणेस्तथा पिशाचिन तथा सिंहासमुत्पत्त्या गजकुम्भान्तरे स्थिता बाहुयुद्धेन यूधे तेनोच्चे श्रीदशारिणा युद्धमाने ततस्तौ तु तस्मान्नागान् महीं गतौ युधातेति संरब्धो प्रहारेति दारुणे ततो वेगात् खमुत्पत्त्या निपत्य च मृगारेण कृप्रहारेण सरश्चामरस्य पृथक्कृतम् उदकृष्य रणे देव्यस्ला वृक्षादिभिरिता दन्तमुष्टितलश्चैव करालश्च निपातिता देवी कृत्वा गदापातेश्चूर्णयामाशचोद्यतं बाष्कलं बिन्दिपालेन बाणेष्टाम्रं तथान्धकम् उग्राश्यमुग्रवीर्यं च तथैव च महानु नेता चतुर्शूलेन वचगान परमेश्वरी बिडालस्याशिनाकायत् पाशयामशिवैश्रा दुर्धरं दुर्मुखं चोभो सरे निन्येमक्ष्यम् एवं संक्षेमाणेषु तु शुशेन्यमहिषासुरा माहेश्वरस्वरूपेण त्राशयमासतान् गणान् काञ्चितुण्डप्रहारेण प्रक्षेपस्तथा प्राण लाङ्गुलताडिताश्चान्यान् सिंहाभ्यां च विदारितान् वेगेन काञ्चिदपरा नादेन भ्रमणेन च निःश्वासपवनेनान्यान् पातयमास भूतलिनिपातप्रमथानेकाम् अभ्यधावत सोऽसुरा सिंहं हन्तुं महादेव्या कोपं चक्रे ततोऽम्बिका सोऽपि कोपान् महावीर्या प्रक्षुण्णमहीतला शृङ्गाभ्यां प्रवतानुच्चांश्चिक्षेप च ननाद च वेगभ्रमणविच्छुन्ना महीतस्य वशीर्यता लाङ्गुलेन हतश्चाब्धि प्लावयामाश शर्वता धृतशृङ्ग विभिन्नाश्च खण्डं खण्डं योरुघना श्वासानिलास्ता सस्सो निपेतुर्नभशोचला इति क्रोध क्षमाद्माता मापतन्तं महाशुरं दृष्ट्वा सा चण्डिकां कोपं तद्विधाय तदा करोत् साक्षित्वा तस्य वेपासं तं बबन्ध महाशुरं तत्याजमायिषं रूपं शोभिबद्धो महामृदे तथा सिंहो भविष्यद्यो यावत् तस्यां विकासुरा चिन्नति तावत् पुरुषा खड्गपाणिर्दश्यता तथैवासु प्रथम देवी चिच्छेद शायकैतं खड्मचर्मणा सार्धं तथा शोभुन् महागजाकरेण च महासिंहं तं च कर्ष जगर्ज च कर्षस्तु करं देवी खड्गेन नरकन्तना ततो महासुरो भूयो माहिशम्भुपुरा स्थिता तथैव क्षोभयामासा त्रैलोक्यं सचराचरं तथा कृत्वा जगन्माता चण्डिकापानमुत्तमं पपो पुनः पुनश्चैव जहासारुणलोचना नदचासुराशोऽपि बलवीर्यमदोद्धता वृषाणाभ्यां च चिक्षेपा चण्डिकां प्रतिभूतनान् सा च तान् प्रेतांस्तेन चूर्णयन्ती शरोत्करे उवाच तं मदोद्धूता मुखरागाकुलाक्षरं देवी उवाच गर्ज गर्ज छलं मूढा मधु यावत् पिबाम्यहं मया त्वयि तत्रैव गर्जस्यन्त्याशु देवता ऋषुर्वाच विमुक्ता समुत्पत्त्या सारूढा तं महास्वरं पादेनाक्रम्य कण्ठे च शूलेनैन मतादयर्स्वताशोऽपि पदाक्रान्तस्तया मुखात् तथा अर्धनिष्कान्त एवासि देव्या वीरेण संवृता अर्धनिष्कान्त एवाशो युद्धमानो महासुरा तया महाशिना देव्या शिरश्चित्वा निपातिता ततो हाहा कृतं सर्वं दैत्यशयनं ननास्तत् प्रहर्षं च परं जगमु सकला देवतागणा तुष्टुभुस्तां सुरा देवीं शदिव्यर्महर्षिभिः जगुर्गन्धर्व पतयो ननेतुश्चाप्सरो गणा स्वस्ति श्रीमार्कण्डेय पुराणे सामणिकुनो देवी महात्मनः शिवसी दुर्गार्पणमस्तु अथ चतो शिवां दुर्गाय नमः ध्यानं कालाभ्राभां कटाक्षैररुकुलभेदां मौलिवन्देन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशकमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धादिरूढां त्रुमन्मखिलं तेजसा पूरयन्तीं ध्यायेत् दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकाम ओम ऋषुर्वाच सक्रादया स्वर्गणानेतेति वीरे तस्मिन् दुरात्मनिशुरारिवले च देव्या तां तुष्टभू प्रणति नम्रसरोधिरांसा वाग्भिः प्रशुल्कोद्गम चारुदेहा देव्या या तत्मदं जगदात्मशक्त्या निःशेष देवगणशक्तिसमूहमूर्त्या तामम्बिकामखिलदेव महर्षि पूज्या भक्त्या नतास्मसु विदधातु शिवानि सानः यस्या प्रभावमतुलं भगवान् अनन्तो ब्रह्म हरस्य नहि वक्तुमलं बलं च सा चण्डिकाखिलजगत्परिपालनाय नासाय च शुभवश्य पतिं करोति या श्री स्वयं सुकृतीनां भवनेश्व लक्ष्मीं पापात्मनां कृतधियां हृदयेषु बुद्धि श्रद्धा शतां कुलजना प्रभस्य लज्जा तां त्वां न तास्म परिपालय देवी विश्वं किं वर्णयां तव रूपमचिन्त्यमेतत् किं चातिवीर्यमसुरक्षयकार भूरि किं चाहिवे सुचरितानि तवाद्भुतानि सर्वेषु देव्य
सुरदेवगणादिकेषु हेतुः समस्त जगतां त्रिगुणापि दोषे न ज्ञायसे हरिहरादिविरप्यपारा सर्वाश्रयाखिलमिदं जगदंसभूता व्याकृता हि परम प्रकृतिस्त्वमाध्यायस्या समस्त सुरता समुदीरणेन तृप्तिं प्रयाति सकलेषु मखेषु देवी स्वाहा शिवे पितृगणस्य च तृप्तिः हेतुरुच्चार्यसे त्वमतेव जनेष्वदाचा या मुक्तिः हेतुरविचिन्त्य महाव्रता त्वम् अभ्यस्यते सुनियतेन्द्रिय तत्त्वसारे मोक्षार्थिभिर्मुनिभिरस्त समस्त दोषैर्विद्याशिषा भगवती परमा हि देवी शब्दात्मिका शुम्लर्गेजुषां निधानामुद्गीत रम्य पदपाठवतां च साम्नां देवी त्रयीं भगवती भवभावनाया वार्ता च सर्वजगतां परमार्तिहन्त्रे मेधाशि देवी विदिताखिलशास्त्रसारा दुर्गा श्रीदुर्ग भवसागरनोरसंगा श्रीकेटभारि हृदये कृते किव कृताधिवासा गौरी त्वमेव शशिमूलकृतप्रतिष्ठा ईशस्याः सममिलं परिमूढचन्द्राबिम्बानु कारिकनकोत्तम कान्तिकान्ताम् अत्युद्भुतं प्रयतमातुरसां तथापि वक्त्रं लोकसहसा महिषासुरेण दृष्ट्वा तु देवी कुपितं भ्रुकुटिकरालमुद्यञ्च शाङ्कसदृशच्छवियन्न सद्या प्राणान् मुमोच महिषस् तदति विचित्रं गर्जीव्यसि कुपितान्तकदर्शनेन देवी प्रसीद परमा भवति भवाय सद्यो विनाशयति कुपतिकुलानि विज्ञातमेतदधुनेव यदंस्तमेतन्नीतं बलं शुबलं महिषासुरस्य तेषं यथा जनपदेषु धनानि तेषां ये तेषां यशांसि न च सीदति धर्मवर्गाधन्यास्त एव निवृतात्मजवत्यदारा येषां सदा विदयता भवति प्रसन्ना धर्माणि देव शकलानि सदैव कर्माण्यत्यादृता प्रतिदिनं सुकृती करोति स्वर्गं प्रियाति च ततो भवति प्रसादा लोकत्रयेऽपि फलदानुदेवतेन दुर्गे स्मृता हर्षि भीतिमशेषजन्तौ स्वस्ते स्मृतामतिमतीं शुभां ददासि दारिद्र्य दुःख वैहारणिका त्वदन्य सर्वोपकारकरणाय सदार्थचित्ता एव रहतैर्जगतुपेति सुखं तते ते कुर्वन्तु नाम नरकाय चिराय पापं संग्राम मृत्युमधिगम्य दिवं प्रयान्तु मत्वे विनून महितान् विनिहंस देवी दृष्ट्वैव किं न भवति प्रकरोति वश्मा सर्वासुरा नृष्यत्प्रहेणोषि सहस्रं लोकान् प्रयान्द्रुपो सहस्रपूता इत्यम्मतर्भवति तेष्वपि तेति शाद्वी खडप्रभा निकरविस्फुरणस्ततोऽग्रे शूलाग्रकान्तिन विहेन दशोऽसुराणां यन्नागता विलयमन्सुमदुन्द खण्डा योग्याननं तव विलोकयतां तदेतत् दुर्वृत्तवृत्तशमनं तव देविशीलं रूपं तथेतदविचिन्त्यमतुल्य मन्ये वीर्यं च हन्तृहतदेव पराक्रमाणां वैरिष्वपि प्रकृति दैव दया त्वेत्यं केनोपमा भवतु तेष्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्राचित्ते कृपा समरनिष्ठुरता च दृष्ट्वा त्वय्येव देवी वरदये भुवनत्रयेऽपि त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा नीतादिवं रुगुणा भयमप्यपास्ता भस्माकमुन्मदशुरारि भुवं नमस्ते शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके घण्टासुनेन पाहि चापज्यानि सुनेन च प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्षण दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरि सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भवं खड्गशूलगदादीनि यानि चात्राणि नित्यम्बिके करवल्लभशृङ्गेनि तैरस्मान् रक्ष सर्वथा ओं रसुर्वाच एवं स्तुता सुरदिव्य कुष्मीर्नन्दनोद्भवे अर्चिता जगताधात्री तथा गन्धानुलेपने भक्त्या समस्ते स्त्रितशेर दिव्य धूपे धूपिता प्राहा प्रसाद सुमुखी समस्तांशुन प्रणतांशुरान् देव्युवाचा देतां तरसा सर्वे यदस्मत्तो विवाञ्छितं देवा ऊचुः भगवत्या कृतं सर्वं न किञ्चिदवशिष्यते यदयं निहता शत्रुरस्माकं महिषासुरा यदि चापि वरोदयस्त्वस्माकं महेश्वरी संस्मृता संस्मृतात्मनो हिंसेता परमापदा यश्च मर्त्यास्तवैरे विस्त्वां स्तोत्यमलानने तस्य वित्तर्ति विभवैर्धनधारादिशं पदां प्रद्येष्मत्प्रसन्ना त्वं भवेता सर्वदां विकिरस्रुवाचा इति प्रसादिता देवैर्जगतोऽर्थे तथात्मना तथेत्युक्त्या भद्रकाली विभुवान्तर्हिता निपात्ये तत्कथितं भूपं शम्भूता सा यथा पुरा देवी देवशरीरेभ्यो जगत्त्रयेतेष्णि पुनश्च गौरी देहाश्च समुद्भूता यथा भवते वधाय दुष्टे दत्यानं तथा सुमनिशं वयोरक्षणाय च लोकानां देवानामुपकारिणी तत्शृणुष्व मया ख्यातं यथावत् कथयामि ते ह्रीं ओम स्वस्ति श्रीमार्कण्डेयपुराणे सामवेदे देवी महात्म्यां चतुर्थोत्सव श्री दुर्गार्पणमस्तु दुम दुर्गाय नमः पंचमोत्सवं दुम दुर्गाय नमः अस्य श्री उत्तर चतुश्चारुदर्शी महासरस्वती देवता अनुष्टुप छन्दः भीमा शक्तिः भ्रामरी बीजं सूर्यस्तत्वं श्यामवेदस्वरूपं महासरस्वती प्रीत्यर्थे उत्तर चरित्रपाठे विनियोगः ध्यानं घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकं हस्ताब्जैर्दधतीं घनान्तविलस शीतांस्ततुल्यप्रभां गौरी देहि समुद्भवां त्रिजगता माधारभूतां महा पूर्वामत्र सरस्वतीमनुभजे शुम्भादिदेत्यार्दिनीं ओं क्लीं रुसुर्वाचा पुरा शुम्भनुशुम्भाभ्याम् असुराभ्यां सचिपते त्रैलोक्यं यज्ञभागाश्च हृतावद मदबलाश्रया तावेव शूरेतां तद्वा दधिकारं ततेन्दवं कौमेर मथयाम्यं च चक्राते वरुणस्य च तावेव
पन्नर्धिं च चक्रतुर्वहिनी कर्म च ततो देवा बनुर्धूता भ्रष्टराज्यापराजिता हृताधिकारास्त्रिदास्ताभ्यं सर्वे निरागता महासुराभ्यं तां देवीं संस्मरन्त्यपराजितां तयास्माकं वरो दत्तो यथापत्सु स्मृताखिला भवतां न शिष्यामि तत्क्षणात् परमापदा इति कृत्वा मतिं देवा हिमन्तु नगेश्वरं जग्मुस्तत्र ततो देवीं विष्णुमायां प्रतुष्टुभुः देवा ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै नेताप्रणताश्मतां रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नाय चेन्दुरूपिण्यै शुकायै सतं नमः कल्याणे प्रणतां वृद्धे सिद्धे कूर्मो नमो नमः नैऋत्ये भूप्रतां लक्ष्मी सर्वाण्येते नमो नमः दुर्गायै दुर्गपारायै शारायै सर्वकारुण्यै ख्याते तथैव कृष्णायै धूम्रायै सतं नमः अतिसौम्याति रौद्राय नतास्तस्मै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यकृते नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनेत्यभिधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु व्रतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तिष्ठरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणाम् अधिष्ठात्री भूतानां चाखिलेषु या भूतेषु शतं तस्यै व्याप्ति देव्यै नमो नमः चिद्रूपेण या कृष्णम् एतद् व्याप्ता स्थिता जगत् नमस्तस्यै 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 नमो नमः स्थितासुरे पूर्वमविष्टसंशया तथा सुरेन्द्रेण उदनेषु सेविता करोतु शानः शुभहेतुरेश्वरी शुभानि भद्राण्यभिहन्तु चापदा या साम्प्रतं चोद्धति दैत्यपातिरश्माभिरीसा च सुरे नमस्यते या च स्मृता तत्क्षणमेव हन्तिना शर्वापदो भक्तिविनम्रमूर्तिभिर्सृवा च एवं स्तवादियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याये होतो ये जानेभ्यानपनन्दना शाव्रवृतांशुरान् शुभ्रोर्भवद्वेस्तु यतेऽत्र का शरीरकोश तश्चास्या समद्भूता ब्रवीत् शिवात् स्तोत्रं ममेतत् क्रियते शुम्भ दैत्यनिराकृते देवे शमिते समरे शुम्भेन पराजिते शरीरकोशाद्य पार्वत्या निश्चिताम्बिका कौशिकेति समस्तेषु स्तोतो लोकेषु गीयते तस्यां निर्गतायां तु कृष्णा भूष्यापि पार्वती कालकेति समाख्याता हिमाचलकृताश्रया ततोमिकां परं रूपं बिभ्राणां सुमनोहरं ददर्श चण्डो मुण्डश्च वृत्यो शुम्भनिशुम्भयोष्टाभ्यां शुम्भाय चाख्याता अतीव सुमनोहरा काप्यास्ते स्त्री महाराजा भाषयन्ति हिमाचलं नैव तादृक् क्वचिद् रूपं दृष्टं केनचिदुत्तमं ज्ञायतां काप्यशो देवीं गृहीतां च सुरेश्वरा स्त्री रत्नमति चार्व्यङ्गी द्योतियन्ति दशत्विषा सा तिष्ठन्ति दैत्येन्द्रा तां भवान् द्रष्टुमर्हति यानि रत्नानि मणियो गजाश्वादीनि वै प्रवोत्रौल्यके तु समस्तानि साम्प्रतं भान्ति ते गृहे एरावता समानेतो गजरत्नं पुरन्दरात् पारिजात तरुश्चायं तथैवोच्चे श्रवाहया विमानं हंस संयुक्तां एते तिष्ठति तेऽङ्गणे रत्नभूतमिहानीतं यदा शीद्वे धसोद्भुवं निधिरेश महापद्मा समानीतो धनेश्वरात् किञ्जल्कनीं ददौ चाब्दिर्मालामम्लान पङ्कजां छत्रं ते वारुणं गेहे काञ्चनस्रावि तिष्ठति तथायं शिन्दनवरो यः पुरासीत् प्रजापते मृत्योरुत्क्रान्तिदानाम शक्तिरिषा त्वया हर्ता पासा सलिलराजस्या भ्रातुस्तव परिग्रहे निशुम्भस्याब्धिजाताश्च समस्तारत्नजातया वह्निरपि ददौ तुभ्यम् अग्निशोचे चबाससि एवं दैत्येन रत्नानि समस्तान्यार्तानि ते स्त्रीरत्न मेषां कल्याणी त्वया कस्मान् निगृहीते ऋषिरुवाच शम्येति वचा शुम्भा सततातण्डमुण्डयो प्रेषयामास सुग्रीवं दूतं देव्या महाशुरं यति चेति च वक्तव्या सगत्वा वचनं मम यथा चाप्येति सम्प्रीत्या तथा कार्यं त्वया लगौ सा तत्र गत्वा यत्रास्ते शैलद्योतेति शोभने तथा चा देवीं तां तथा प्राह श्लक्षं मधुरयाग्रौ दूतवाचा देवी दैत्येश्वरा शुम्भस्त्रैलोक्ये परमेश्वरा दूतोऽहं प्रेषितस्तेन श्वशका समिहा गता अव्याहताज्ञ सर्वासु याशदा देवयोनिषु
निर्जिताखिल दैत्यारी शायदाहस्रणो सुततमं त्रैलोक्यमखिलं मम देवावशानुगा यज्ञभागान् अहं शर्वानुप्रश्नामि पृथक् पृथक् त्रैलोक्ये रत्नानि मम पश्यान्यसे सता तथैव गजरत्नं च हत्वा देवेन्द्रवाहनं क्षीरोदमथनोद्भूता मशिवरत्नं मम परे उच्चैस्रव शंसज्ञं तत्प्रणिपत्य समर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु चारत्न भूतानि भूतानि तानि मय्ये विशोभने स्त्रीरत्न भूतां त्वं देवी लोके मन्यामहे वयं सा त्वमस्मानुपागच्छ यतो रत्नभुजो वयं माम्बा ममानुजम्बापि निशुम्भमुर्विक्रमं भजत्वं चञ्चलापाङ्गि रत्नभूषासि वै यथा परमेश्वरे मतलं प्राप्स्यसे मत्प्रगृह्यात् एतद्बुद्ध्या समालोच्य मत्परै घरितामृजारसुर्वाच इत्युक्ता सा तदा देवी गम्भीरान्ता स्मिता जगो दुर्गा भगवती मुद्रा येदं धार्यते जगद्देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किंचित वयोदितं त्रैलोक्याधिपते शुंभो निशुंभश्चापि तादृशा किं त्वत्र प्रतिज्ञातं मिथ्या तत्कृते कथं श्रूयतामल्पबुद्धित्वात् प्रतिज्ञाया कृता पुरा यो मां जयति संग्रामे यो मे दर्पव्युपहति यो मे प्रतिबलो लोके शमे भर्ता भविष्यति तदा गच्छति सम्भूत्रा शुंभो वा महाशुरा मां जित्वा किं च निर्णात्रा पाणिं गृह्णातु मे लघु दूतवाचाभिवृताशिमेव त्वं देवी ब्रूहि ममाग्रता त्रैलोक्ये कापमा तिष्ठे दग्रे शुम्भ निशुम्भयो अन्येषामपि दैत्यानां सर्वे देवानवै युधि तिष्ठन्ति सम्मुखे देवी किं पुनः स्त्री त्वमेमिका इन्द्राद्या शकला देवा तत्सुर्येषां संयुगे शुम्भादीनां कथं तेषां स्त्रीप्रिया शम्भुकं सा त्वं गच्छ मये भोक्ता पार्श्वं शुम्भ निशुम्भयो केशाकर्षण निर्धूता गौरम्बा न गमिष्यति देव्युवाच एवमेतत् बले शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञामि यद् नालोचिता पुरा सा त्वं गच्छ मयोक्तं ते यदे तत्सर्वमादृता तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु तत् ओम हम सत्यसि मार्कण्डेय पुराण श्रावण देवी महात्म्य नाम पंचमो शिव दुर्गार्पणमस्तु षष्ठो शिवां दुम दुर्गायै नमः ध्यागादेश्वर विष्टरां फणिफणो तंशोरुरत्नावलीं आश्वद्देहि दिवा वाश्वद्देहि लतां दिवाकरनिवां नेत्रत्रयोद्भाषितां माला कुम्भकपालिनी रजकरां चन्द्रार्धचूडां परां शर्वज्ञेश्वर भैरवाङ्निलयां पद्मावतीं चिन्तये ओम ऋसुवाच इत्याकर्णवचो दिव्या साधु तोमरसपूरिता समाचष्ट समागम्य दैत्यराजा विस्त्रात् तस्य दूतस्य तद्वाक्यं मर्कण्यसुरार् तथा सक्रोधप्राह दैत्यानामधिपं धूम्रलोचना हे धूम्रलोचना सुत्वं श्वसैन्य परिवारिता तामानैव लादृष्टां केशाकर्षणविबलां तत्परित्राणदाः कश्चिद्यदिवो तिष्ठते परः शान्तव्यो मरोवापि यक्षो गन्धर्वे वा ऋसुवाच तेनाज्ञप्तस्तथा शीघ्रं सदैत्यो धूम्रलोचनावृता षष्ट्या सहस्राणाम् असुराणां ततं यो सा दृष्ट्वा तां ततो देवी तुहिनाचल संस्थितां जगादोच्य प्रयाहितमूलं शुम्भ निशुम्भयो न चेत्याद भवति मद्वर्तारमुपेष्यति ततो बलान्य हमेशा केशाकर्षणविहुलां देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलशम्प्रताबलान्ययशि मामेवं ततः किं ते करोम्यहं ऋसुवाच इत्युक्ता शोभ्य धावत्ताम् असुरोधूम्रलोचन हुंकारेणेव तं वशमा सा चकाराम्बिका तथा अतिक्रुद्धं महाशैन्यम् असुराणां तथाम्बिकां विवर्षसाय तीक्ष्णेस्तथा शक्तिः स्पृश्यते दुतोऽसुता क्रोपात् कृत्वानादं शुभैर्वं पपातासुरसेनायां सिंहो देव्या शुभानः कांश्चित् करपरारेण दैत्यानाशेन चापरान् आक्रमचादरेणान्यान् साजगान् महासुरान् केशांश्चित् पाटयामासा नखैः कोष्ठानि केसरी तथा तलप्रहारेण स्रांसि कृतवान् पृथक् विच्छिन्न बाहु शिरसा कृतास्तेन तथा परे पपौ चारुद्रं कोष्ठादन्येषां धृतकेसराक्षणेन तद्बलं शरवं क्षयं नीतं महात्मना तेन कृष्णदेव्या वाहनिनातिकोपना श्रुत्वा तं सुरं देव्या नेतं धूम्रलोचनं बलं चक्षितं कृष्णं देवी श्रीना तथा चकोपदैत्याधिपति शुम्भाप्रस्फुरितादरा आज्ञापयामास च तौ चण्डमुण्डो महापसो हे चण्ड हे मुण्डबलैर्हुवि परिवारितो तत्र गच्छत गत्वा चा साशमानीयतां लघुकेशेष्वक्रस्य वद्वा यदि वा संशयोमिति तदा शेषायुधे सर्वे रसैर्विनिहन्यतां तस्यां हतायां दुष्टायां सिंहे च अवनिपातिते शीघ्रमागम्यतां वद्वा गृहीत्वा तामथामिकाम् ओम हम स्वस्ति मार्कण्डेय पुराण श्रावण देवी महात्म्य नाम सरस्वती दुर्गार्पणमस्तु सप्तमो शिवा ओम दम दुर्गाय नमः ध्यानं ध्याये अमृतनपीठे शुककल्पटतं शरणमतीं श्यामलांगीं न्यस्तेकाङ्घ्रिं सरोजे शशि सकलधरां वल्लीकीं वादयन्तीं कहलारावद्धमालां नियमितबलश्चोलिकां रक्तवस्त्रां माताङ्गीं शङ्खपात्रां मधुरमधुमदां चित्रकोद्भाषिभालाम् ओम ऋसुवाच आज्ञाप्तास्ते ततो दैत्या चण्डमुण्डपुरोगमा चतुरङ्गबलोपेता ययुरभ्युद्यतायुधा दादृशस्ते ततो देवी मीषद्दाशं व्यवस्थितां सिंहस्योपरि शैलेन्द्र सिंहे मैतिकाञ्चने तेन दृष्ट्वां तां समादातु मुद्यमं चक्रुद्धिता आकृष्टचापात् सिद्धरास्तथा नेत्रसमीपगा तथा कोपं चकारोचे रम्भिकातानेन प्रतिकोपेन चास्य वदनं वशी वर्णबहुत्यदा भ्रुकुटिकुटिलातस्य ललाटफलकादितं कारी करालवदना निष्कान्ताशिपासनि विचित्रकटवाङ्गधरा निर्मला विभूषणा द्वीपचर्मपरिधाना शुष्कमांसातिभैर्वा अतिविस्तारवदना जिह्वा ललनविष्णा निमग्ना रक्तनयना नादा पूरतदङ्मुखा सा वेगेन विविधता घाति अन्तिमासुरान् सैन्ये तत्र सुराणीन मवक्ष्यत तद्बलम्
पाष्णिग्रहं कुशग्रोही अधघण्टा शमनवितान् समादयैक हस्तेन मुखे चिक्षेप वारणा तथैव योधं तुर्गे रथं सारथिना शा निक्षिप्य वक्त्रे दस्ने चर्वन्ततिभैरममेकं जग्रा केशेषु ग्रीयवामथ च परम्पादेन क्रम चैवान्या मुरेशान्य पपोते यतेन उक्तानि शस्त्राणि मास्त्राणि तथा सुलिमुखेन जग्रा हस्ता दस्नेर् मतिथान्यपि बलीनां तदबलं सर्वमस्माणां दुरात्मनं अमर्दा भक्षे यच्चान्या नन्याश्चाताडयत् तथा असिना निहता केचित् खड्वाङ्गताडिता जगमुर्विनाशमस्रदन्ताघ्राव्यथास्तथा क्षणेन तद्बलं सर्वामस्माणां निपातितं दृष्ट्वा चण्डो भिदुद्रावा तां कालीमतिभीषणां सर्वर्षैर्महाभीमेर्मीमाक्षीं तामाश्रा चादयमास्य चक्रेश्य मुण्डं क्षेप सहस्रसा तानि चक्राण्येकानि विषमानानि तन्मुखं बहुरेथार्कबिम्बानि शुभहूनि घनोदरं ततो जहा शातिरुषा भीमं भैरवनादनि काली कराल वक्त्रांतर दुर्दर्श दशनोज्जला उत्थाय च महासिंहं देवी चण्डमधावता गृहीत्वा च केशेषु शस्तेनासिनाच्छिनत् अथ मुण्डो व्यधावतां दृष्ट्वा चण्डं निपातितं तमप्यपातेत् भूमं खड्गाभिहतं वृषा हतशेषं तथा सैन्यं दृष्ट्वा चण्डं निपातितं मुण्डं च महावीर्यं दशो वेजे भयातुरं शिरश्चण्डस्य काली च गृहीत्वा मुण्डवे च प्राह प्रचण्डाट्टहासं मिश्रमभ्येत चण्डिकां मया तवात्रोपयतो चण्डमुण्डो महापशु यद्विघ्नेश्वरं शुम्भं निशुम्भं च हनिष्यति हनिष्यसि ऋसृवा च तावान्नितो ततो दृष्ट्वा चण्डमुण्डो महास्त्रोवाच कालीं कल्याणी ललितं चण्डिकावचा यस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डेति ततो लोके ख्याता देवी भविष्यति। ओम हम स्वस्ति मार्कण्डे पुराण सामर्पण देवी महात्म्यां सुश्वासी दुर्गार्पणमस्तु। अष्टमो शवः। ओम दुम दुर्गाय नमः। ध्यानम् अरुणां करुणातरङ्गिताक्षीं धतपाशाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृतां मह्योखेरहमित्येव विभावये भवानी। मम ऋसृवाच चण्डे चानीते दैत्ये मुण्डे चाबनिपातिते बहुलेषु च सैन्येषु चैतेषु ससुरा तथा कोपपराधीना चेता सुमाप्रतापमन् उद्योगं सर्वसैन्यान् दैत्यानामं दिदेशा अद्य सर्वबलैर्दैत्या षडशीतिरुदायुधा कम्बूनां चतुरशीतिर्नृयान् दुष्यबलैर्वता कोटिवीर्याणि 50 कुलासुराणां कुलानि वै 100 कुलानि धौर्माणां नरकचन्तु मामाज्ञा कालिका दौर्य दामोर्य कालकेयास्तथाशुरा युद्धाय सज्जा निर्यान्तु आज्ञातुरिता मनमा इत्याज्ञाप्य शुरपते शुम्भो भैरवशासननृगां महासैन्या सहस्रैर्बहु विव्रता आयन्तं पण्डिका दृष्ट्वा तस्य न्यामतिभीषणां ज्योत्स्नाय पुरी यमासधरणी गगनान्तरं तथा सिंहो महानादमतिवि वकृतवान्नपा घण्टासुनेन तन्नादम् अम्बिकाचोपयत् धनुर्जासिंह घण्टानां नादापूर तदिङ्मुखान्नादैर्विष्णे काले जिज्ञे विस्तारितानना तम्ननादमुपश्रुता दैत्यसैन्यश्चतुर्दशं देवी सिंहस्तथा काली सरोसे परिवारिता। एतस्मिन्नन्तरे भूपा विनाशाय स्वद्विषां भवायाम सिंहानाम् अतिवीर्यबलान्विता ब्रह्मेश गो विष्णूनां ततेन्द्रस्य च शक्तया शरीरेभ्यो निष्क्रम्य तद्रूपेश्चण्डिकां ययुः। यस्य देवस्य यद्रूपं यथा भूषणवाहनं तद्वदेवी तच्चक्षुरुष्वानयोधिमाये हंसयुक्ति विमानाग्रे साक्षिसूत्रकमण्डलो आयाता ब्रह्मणासक्ते ब्रह्मणीशा विधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिवलया प्राप्ता चन्द्ररेखा विभूषण कौमारी शक्तहस्ता च मयूरवरवाहना योद्युमभ्याययोतेत्यादनम्बिका घोरोपणि तथैव वैष्णवे शक्तिर्गरुडो परिसंस्थिता शङ्खचक्रगदाशार्गा खड्गहस्ताभ्युपाययौ यज्ञबाराहमतलं रूपम या बिभृतो हरे शक्तिं शाप्याययो तत्र वाराहिं बिभृति तनुं नारसिंहिं नृसिंहस्य बिभृतिं सततं प्राप्ता तत्र सटाक्षे पक्षिप्त नक्षत्र सिंहति वज्रहस्ता तथैवेन्द्रे गजराजो परिस्थिता प्राप्ता सहस्रनेना यथा सक्रस्तथैविषा तथा परिवतस्ता भीराशानो से विशक्तिभिः तथा परिवतस्ता भीरीशानो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं प्रीत्या चण्डिकां ततो देवी श्रीरातु बृहस्कान्ता तिविष्णा चण्डिका शक्ति ऋतुग्रह शिवा सतनानि सचाय धूम्र जटिला मीशानमपराजिता दूतत्वं गच्छ भगवान् पार्श्वं शुम्भनिशुम्भयो ब्रूहि शुम्भं नृशुम्भं च दानवावति गर्भितो ये चाने दान वास्तत्र युद्धाय समुपस्थिता त्रयोकिमिन्द्रो बलवतां देवाशन्तु अविर्भुजायूयं प्रयात पातालं यदि जीवतुमिच्छता बलापलेपादत चेत् भवन्तु युद्धकाङ्क्षणा तदा गच्छत तृप्यन्तु मच्चितापसितेन वायतो नियुक्तो धोतेन तया देव्या शवस्यं शिवदूतीति लोकस्मे तथा साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या सर्वाख्यातं महासुरामरसा पूरिता जगमुर् यत्र कात्यायने स्थिता तथा परमविवाग्रे सरशक्तिष्टिविष्णवी बवर्षुरुद्यतामर्षास्तां देवी मम्रारया साचितान् परिणीतान् बाणान् शूलशक्तिप्रश्वदान् चेदलीले आधमाता धनुर्मुक्तेर्महेशुभि तस्राग्र तथा अकाली शूलपादविदारितान् खड्वाङ्गपोतिताश्चानीन् कुर्वती विचरत् तदा कमण्डलु जलाक्षेपयत वीर्यान् हतौ जसा ब्रह्मणि चाकरच्छत्रुनेन निष्मधावति माहेश्वरी त्रिशूलेन तथा जग्रेण वैष्णवी दैत्यान् जगानि कौमारी तथा शक्त्यादिकोपना इन्द्री कुलसपातेन ससोदेतिदानवापेतुर्विदारिता प्रतिभा हृदयरोगिपरवर्षणा कुण्डप्रहार विध्वस्ता दंष्टाग्रक्षतवक्षसा बाराह मूर्ते निपतश्चक्रेण च विदारिता नखैर्विदारिता शान्यान् भक्ष्यन्ति महास्रान्नारसिंहे च चाराजौ नादापूर्ण दिगम्बरा चण्डाट्टहासैरसुरा सेवदूत्य विदूषिता पेतुकृपयं पतितान् तांशखादाथ सा तदा इति मात्रगणं क्रुद्धं
मर्दयन्तं महाशुरान् दृष्ट्वाभिपायैर्विविधैर्नेषुर्देवारिसैनिका पलायन् परान् दृष्ट्वा दैत्यान् मातृगणादितान् योद्धिमव्यायो क्रुद्धो रक्तबीजो महासुरा रक्तबिन्दुर्यदा भूमौ पतत् यस्य शरीरता समुत्पतति मेदिन्यं तत्प्रमाणस्तदाशुरा योधेत्सा गदा पाणिरिन्द्रिशक्त्या महासुरा ततश्चेन्द्रियस्वज्रेण रक्ते बीजम् अताडयत् कुलिशेन हतस्यासु बहुशुस्रावशोणितं शमतस्तुस्ततो योधास्तद्रूपास्तत्पराक्रमा यावन्तः पतितास्तस्या शरीराद्रक्तबिन्दुवातावन्तः पुरुषा जातास्तत्वीर्यबलविक्रमा तेजापि युधस्तत्रा पुरुषा रक्तसमवासमं मात्र विदत्युग्र शस्त्रपातातिभीषणं पुनश्च वज्रे पातेन क्षतमश्व सरो यदा बबाह रक्तं पुरुषास्ततो जातासहस्रसाद् वैष्णवी समरे चैनं चक्रेण अभिजिगान् हातगदया ताडे अमाशयेन्द्रितं सुरेश्वरम् वैष्णवी चक्र भिन्नश्य रुधिरस्रावशम वैसदो सहस्रशो जगद्व्याप्तं तत्पुनः वाणिर्महाशूरे शक्त्या जगान कौमारी वाराही च तथा स नामाहेश्वरे त्रिशूलेन रक्तबीजं महासुरं स चापि गदयादित्या सर्वा एवाहनत् पृथक् मातृष्कोपशमावृष्टो रक्तबीजो महासुरा तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातियो वे रक्तोघस् तेन सच्च सतोऽसुरा तैश्चासुरासक् सम्भूते रसुरे सकलं जगत् व्याप्तमासीत् ततो देवी भयमा जगमृतं तान् उष्णान् सुरान् दृष्ट्वा चण्डिका प्रासत्वर उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्रपात सम्भूतां रक्तबिन्दुर्महाशुरान् रक्तबिन्दो प्रतिशत्वं वक्रेणानेन वेगिना वक्ष्यन्ति चरणे तदुत्पन्नान् महासुरान् विवेशयं दैत्या क्षीणो रक्तगमिष्यति वक्ष्यमाणास्त्वया चोग्रान्नाच्चोत्पत्स्यन्ति चापरे इत्युक्ता तां ततो देवी शूलेन अभिजिगान्तमा मुखेन काली जगरे रक्तबीजस्य शोणितं ततो सा वाच घानाता गद्या तत् चण्डिकां न चास्याभेदं चक्रे गदा पातोल्पिकामपि तस्या तस्य देहात्तु बहु सुस्रावशोणितं यतस्ततस्तु वक्रेण चामुण्डाशं प्रतिच्छति मुखे समुद्गता एष्या रक्तपातान् महाशुरा तांच खादात चामुण्डा पपौ तस्य च शोणितं देवी शूलेन वज्रेण बाणेरसिवृष्टवे जगान् शक्तबीजं तं चामुण्डापीत शोणितं स पपातमयि पृष्ठे सहस्रशङ्खशमाहता निरतक्षमयि पारक्तिबीजो महासुरा ततस्ते हर्ष मतुला मवापुस्त्रिदशा नृपा तेषां मातृगणो जातो नरताशिं मदोद्धतां स्वस्ति श्रीमार्कण्डे पुराणे शामण्डके मन्वन्तरे देवी मातृनामाश्रमो शवासि दुर्गार्पणमस्तु नमो शिवः ओं दं दुर्गाय नमः ध्यानं बन्धूककाञ्चननिभं रुचिराक्षमालां पाशाङ्कुशौ च वरदां निजबाहुदण्डे बिभ्राणमुन्दुशकलाभरणं त्रिनेत्र मर्दाम्बिकेशमनिशं वपुराश्रयामि ओं राजवाचा विचित्रमिदमाख्यातं भगवन् भवता मम देवाश्चरित महात्म्यं रक्ते बीजवदाश्रितं भूयश्चेक्ष्यामि हम श्रोतुं रक्ष बीजे निपाते चकार शुम्भो यत्कर्मा निशुम्भश्चाति कोपना रसरुवाचाचकार कोपमतलं रक्ते बीजे निपाते शुम्भाशुरो निशुम्भश्च हतेष्वन्येषु च विहन्यमान्यं महाशयना विलोक्य अमरसमुद्वहन् अभ्यधावन्य शुम्भूता मुख्य असुरसेनया तस्याग्रतस्तथा पृष्ठे पार्श्वयोश्च महासुरा संदष्टोष्टपुटाकृद्वा हन्तुं देवीमुपायो आजगाम महावीर्य शुम्भोऽपि स्वबलैर्वता निहन्तुं चण्डिकां कोपात् कृत्वा युद्धं तु मात्रवि ततो युद्धमशीवासि देवा सुमुनिशम्यो सर्वर्षमतीवोग्रं मेघयोरिविमर्शतो चिच्छेदास्तान् सरान् देवी चिच्छेदास्ताभ्यां चण्डिकां श्वशरोत्करे ताडयमाश्चाङ्गेषु शस्त्रौघैरसुरेश्वरो निशुम्भो निशितं खड्गं चर्म चादाय सुप्रभम् अताडयन् मूर्तिसिंहं देव्या वाहनमुत्तमं ताडिते वाहने देवी सुरव्रणाशमुत्तमं निशुम्भस्याशु चिच्छेदात् चर्म चाप्यष्टचन्द्रिकं छिन्ने चर्मणि खड्गे च शक्तिं चिक्षेप शोषुरा तामप्यश्य दुदाचक्रे चक्रेणाभिमुखागतां कोपादमातो निशुम्भाता शूलं जग्राहदान् वा आयातं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविध्याय तदांसोऽपि चिक्षेव चण्डिकां प्रति शापि देव्या त्रिशूलेन भिन्ना वश्मत्वमागता तथा परशुहस्तं तमायन्तं दैत्यपुङ्गमान्तिं देवी बाणौघैरपातयत् भूतले तस्मिन् निपतते भूमनिशुम्भे भीमविक्रमे व्यातरते विशङ्कृत्या प्रेयो हन्तमम्बिकां सार्थस्तथात्युच्चैर्गृहीत परमायुधे भुजैरष्टाभिरतुलैर्व्याप्यासे सम्भवो नवातमायन्तं समालोक्य देवी शङ्खमवादयत् च शब्दं चापि धनु सच्चकारातिविदुष्यं पूरयमाश्कवो निजघण्टास्मरणेन च तत्समस्तदैत्यसेनानं तेजोवद् विधायिना तथा सिंहो महाना यस्त्याजते महामतिपुर्यामाश गगनं गां तथैव दिशो दश तथा काली समुद्रवत्या गगनं गगनं श्याम ताडयत्कराभ्यं तन्निनादेन प्राक्षणास्ते रोहिताट्टाटास्मश्वं सुदूति चकारहते शब्दैर्श्रास्यसु शुम्भकोपं परं यौ द्वातमस्तिष्ठति व्याजहाराम्बिकाय यदा तदा जयते विहितं देवी राकाशसंस्थिते शुम्भेनागत्या शक्तिर्मुक्ता ज्वालातिविष्ण आयान्ति बहिर्कूटाभासानस्ता महुलकया सिंहनादेन शुम्भस्या व्याप्तं लोकान्तरयान्तरं निर्गातनेषु घोरो जितवानवनीपते शुम्भेन्मुक्ताञ्चरान् देवी शुम्भस्तत् प्रहिताञ्चरान् छेदश्वसरेरुगे सस्रोत सहस्रसा तथा सा चण्डिका कृत्वा शूलेन विजिगान्तमा तथा सा तदा व्यतो भूमौ मूर्छितो निपपातः
ततो निशुम्भा सम्प्राप्य चेतनामात्यकारमुका आजगाम सरदेवी कालीं के सुनिय तथा पुनश्च कृत्वा बाहुनां मयूतं धनुजेश्वरा चक्रायुधेन द्वितीयश्चादयमाश्चण्डिकां ततो भगवती क्रुद्धा दुर्गा दुर्गातिनाशिनी चेतां चक्राणि स्वसर एषायकाशितां ततो निशुम्भ वेगेन गदां मादा चण्डिकां अभ्यधावत वैहन्तुं दैत्यशेना क्षमापृता तस्यापतते वासु गदां चिच्छेद चण्डिका खड्गेन धारेण स च शूलं समादते शूल हतं क्षमायान्त्यं निशुम्भमम्रार्दनं हृदि विव्याध शूलेन वेगाभिद्येन चण्डिका भिन्नश्य तस्य शूलेन हृदयान्नि शतोपराबलो महाबलो महावीर्यस्तिष्ठेति पुरुषो वदन् तस्य निष्कामतो देवी प्रहस्यासु नवत्तता सरश्चिच्छेद खड्गेन ततोषाव पतद्भुवि तथा सिंहश्च खादोग्रं दृष्टाचूर्ण स्रोधरान् असुरांस्तान् तथा काली शिवदूती तथा प्राण कौमारी शक्ति निर्भिन्ना के चिन्नेश्वर महाशुभा ब्रह्माणि मंत्र पूजन तो निराकृतमाश्वरी त्रिशूलेन भिन्ना पेतुस्तथा परे बाराहि टुंग घाटेन केचित् चूर्णी कृता भुवि खंडं खंडं च चक्रेण वैष्णव यदानिव कृता वज्रेण चंदे हस्ताग्र विमुक्तेन तथा परे केचिद्विने शुरशुरा केचित् नष्टा महाहवात भक्षिताश्चापरे काली शिवदूती मृगादिपवम् ओम स्वस्ति श्रीमार्कण्डे पुराण सामणिक देवी महात्म्य नमः शिवाय श्री दुर्गा अर्पणमस्तु नमो ओम दशमोऽध्याय ओम दशमोऽशवः ओम दुम दुर्गाय नमः ध्यानम् उत्तप्त हेमरुचिरां रविचन्द्रवहनिं नेत्रां धनुष्यरयुतां कुशपाशशूलं रम्यैर्भुजैस्तदतीं शिवशक्तिरूपां कामेश्वरीं हृदि भजामि दितेन्दुलेखां वृषुर्वाचा निशुम्भं नीतं दृष्ट्वा भ्रातरं प्राणसंहितं हन्यमानं बलं चेवात्सम्भा क्रुद्धो ब्रवीद् चाबलाबले पादुष्टितुं मा दुर्गे कर्माः अन्यसां बलमासत्य युधस्य याति मानिनी देवी वाच एके वाहं जगत्तित्या द्वितीया कमम परापश्यतां दुष्टमय्येव विशन्त्यो मद्विभूतया तथा समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयं तस्या देवास्तनो जग्मुरेके वाशी तदाम्बिका देवी वाच अहं विभूता बहुवीर्यः रूपे रेजासिता तस्संहतं मयिके वा तिष्ठामि याजस्त्रो भवश्रुवाच तथा प्रवृत्ते युद्धं देव्या शुम्भशचोभय पश्यतां सर्वदेवानां असुराणां च दारुणां सर्वशेषते सस्रे तथा स्वस्य विदारुणे तयोर्युद्धमय विवोद्भूया सर्वलोकभयङ्करं दिव्यान्यश्नान्य ससो मुमुचो यन्यताम्बिका भवञ्चतानि दैत्येन्दस् तत्प्रतिघात कर्तव्य मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी भवञ्च लीलये वोग्र हुंकारोच्चारणादिभिः तथा शर शतर्देवी माच्छादयत सोऽसुरा सापि तत्कुपिता देवी धनुश्चेद चेशुभिः छिन्ने धनुषि दैत्येन्दस्तथा शक्तिमथा दते छिन्नच्छेद देवी चक्रेण तापवश्यकरे स्थितां तथा खड्गमुपादाय सततनुत अभ्यधावत ता देवी दैत्यानां दिपेश्वरा तस्यापतते वाशु खड्गं चिच्छेद चण्डिका धनुर्मुक्तेषु तेर्वाणेश्चर्मचारकरामलम् हताश्वसा तदादित्यश्चिन्नधनुभावशारथि जग्राह मुद्गरं घोरं मम्मिकानिधिनियुध्यता चिच्छेदापततस्तस्य मुद्गरं निस्तेसरे तापि शोभे धावतां मुष्टिमुद्यं विवेगवान् समष्टिं पातयामास तदेवदित्यपुङ्गमं देव्यास्तं चापि शादेवीं तले नोरस्यताड्यतलप्रहाराभियतो निपतातमहि तले शादेति राजा श्वेष पुनरेव ततोत्थितो उत्पत्स्या प्रगच्छ्य देवी गङ्गमास्थिता तत्राविशन् राधारा युदेतेन चण्डिका नियुद्धमुखे तदादेत्य चण्डिका च परस्परं चक्रतु प्रथमं सिद्धिमुनिविषयकारकं ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिकाशः उत्पात्य भ्रामयामास चिचेतर्धरणीतले सक्षिप्तो धरणी प्राप्य मुष्टिमुद्यं विवेगिता अभ्यधावत दुष्टात्मा चण्डिकानिधनेच्छयातमायान्तं ततो देवी शर्वदैत्यजनेश्वरं जगत्यां पातयामाशाद् शूलेन वक्षसि शागता शुकपातोर्वास् देवी शूलाग्रवीक्षता चालयन् सकलां पृथ्वीं शाबद्वीपा च पर्वतां तथा प्रचण्डमखिलं धते तस्मिन् दुरात्मनि जगत्स्वास्थमति वापा निर्मलं चावन्नवा उत्पातमेकशुल्का ये प्रागाः संस्ते क्षमं ययुः सरितो मार्गवाहन्यस्तथा संस्तत्रपातिते ततो देवगणा शर्वे हर्ष निर्वरमानसा बभूवुर्नियते तस्मिन् गन्धर्वालितं जगो अवादयन् तथैवान्ये न नेतुश्चाप्सरो गणा बभूव पुण्या तथा वाता शुप्रभो उद्दिवाकराज्यज्वलश्चाग्नयः शान्ता शान्ता जगजनि तस्मिन् ओम ओम स्वस्ति श्रीमार्कण्डेय पुराणे सामणिक देवी महात्म्यं नाम दशम श्री दुर्गार्पणमस्तु अत एकादशोऽश्वः ओम दुम दुर्गायै नमः ध्यानं बालरविद्युतिमिन्दुकिरीटां तुङ्गकुचां नयनत्रययुक्तां स्मेरमुखीं वरदाङ्कुशपाशा भीतिकरां प्रभजे भुवनेश्वरीं ओम ऋषिरुवाचा देव्या हते तत्र महास्वेन्द्रेश्वेन्द्रासुरावह्निपुरोगमास्तां कात्यायनी तुष्टु वृष्टिलावाद् विकाशिता देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर जगतोऽखिलस्य प्रसीद विश्वेश्वरी पाहि विश्वं त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महेश्वरूपेण यतः स्थितासि अपां स्वरूपस्थितया त्वयेता दाप्यायते कृष्णवलङ्गवीरे त्वं वैष्णवी शक्तिरन्तवीर्वा विश्वस्वीजं परमासि माया सम्मोहितं देवि समस्तमेतत् तुम्बे प्रसन्ना भुवमुक्तिहेतु विद्या समस्तास्तवे देवी भेदा श्रिया समस्ता सकला जगत्सु त्वयैकया पूरितमं ये तत्काते स्तुति स्तभ्य परापरोक्ति शर्वभूता यदा देवी स्वर्गमुक्तिप्रदायिनी त्वं स्तुतया
तमस्तुतास्तुतये का भवन्तु प्रमुक्तया सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गदेवी नारायणी नमस्तुते कलाकाष्ठादिरूपेण प्रेरणां प्रदानि विश्वस्योपरतो शक्ति नारायणी नमस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमस्तुते षष्टिस्त्रीविनाशानां शक्तिभूते स्नाते गुणाश्रय गुणमये नारायणी नमस्तुते शरणागत दीनात्र परित्राणपरायणे सर्वास्वर्थे रे देवी नारायणी नमस्तुते हंसयुक्त भवानस्ते ब्रह्माणि रूपधारिणी कोसमशरिके देवी नारायणी नमस्तुते शूलचंद्र हितरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणी नमस्तुते मयूर कुंकुटप्रते महाशक्तिधरे नघे कौमारी रूप संस्थाने नारायणी नमस्तुते शंख चक्र गदा शार्गा गृहीत परमायुधे प्रसीद रूप वैष्णवी रूपेशे नारायणी नमस्तुते ग्रहीतोग्र महाचक्रे दंष्टो धृत वसुंधरे बाराह रूपिणी शिवे नारायणी नमस्तुते नृसिंह रूपेण उग्रेण हंतुम दैत्यान् कृतोद्यमे त्रैलोक्य त्राण सहिते नारायणी नमस्तुते क्रीटिनी महावज्र सहस्र नैनोज्वले तत्र प्राण हरेचेन्द्री नारायणी नमोस्तुते शिवदूती स्वरूपेण हत दैत्य महाबले घोर रूप महाराभे नारायणी नमोस्तुते दंष्टाकराल बदने सरो माला विभूषणे चामुंडे मुंडवतने नारायणी नमोस्तुते लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टे श्वधे ध्रुवे महारात्रि महाविद्ये नारायणी नमोस्तुते मेधे सरस्वती वरे भूति बावृतांसी नियते तुम प्रसिदेशी नारायणी नमोस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भव्यस्थाने देवी दुर्गे देवी नमस्तुते तदेव नमस्म्यं लोचनत्रैवोचितं पातु न सर्ववितिभ्य कात्यायनी नमस्तुते ज्वाला कराल मत्युग्रम शमरसूद्रम त्रिशूलं पातु नोभितर्भद्रकाली नमस्तुते हनस्ति दैत्य तेजांसि श्वनेना पूर्यया जगत्साघण्टा पातु ने देवी पापेभ्यो नाशुतानि वा असुरा शगवसा पंकचर्चिते चर्चितस्ते करोज्ज्वला शुभाय खड्गो भवतु चण्डिके त्वां वयं रोगान् शेषान् अपहंसि तुष्टा रुष्टा तुकामान् सकलान् अभीष्टान् त्वामाश्रितानां नमपन्नराणां त्वामाश्रिताय सहतां प्रयान्ति एतत् कृतं यत् कृतं त्वयाद्या धर्म द्विषां देवी मासुराणां रूपैरनेकैर्बहुधात्ममूर्तिं त्वामिक तत् प्रकृतिकान्य विद्येश्वास्त्रेषु विवेकद्वीपेष्वादेषु वाक्येषु चाका त्वदन्य ममत्वकर्तेदि महान्धकारे विभ्रामैत्ये तदतीव विश्वं यक्षांस्यत्तोग्रविशासनागा यत्रारयो दस्यु बलानि यत्रा दावान्वतत्रावधि मध्ये तत्तस्तातुं परिभाषि विश्वं विश्वेश्वरी तुं परिभाषि विश्वं विश्वात्मकाधारे अशीति विश्वं विश्वेश्वन्द्या भवति भवन्ति विश्वाश्रया ये त्वयि भक्ति नम्रा देवी प्रसीदि परिपालन नोरवीते नित्यं यथा शुरवदा धनुते दधुने विशद्य पापानि सर्वजगतां प्रसमने आशोत्पात पाकजनिताशमपसर्गान् प्रधान प्रसिद्ध त्वं देवी स्वार्तिहारिणी त्रिलोकवासिनामिति लोकान् अमृतां भव देवी वाचा वरदाहं स्वर्गणा भरं येन मनसेच्छथ तं ऋणदुं प्रयच्छामि जगतामुपकारकं देवा ऊचु सर्वा बाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमश्मद्वैर्विनाशनं देव्युवाचा वैवस्वतेन्तरे प्राप्ते अष्टाविंशतितमे युगे शुम्भो निशुम्भश्चैवान्या व्युत्पत्स्येते महासुरो नंद गोपग्रहे जाता यशोदागर्वशं ततस्तो न शिष्यामि विन्ध्याचल निवासिने पुनरप्यति रौद्रेण रूपेण पृथ्वीतले अवतीर्य हनिष्यामि विचिन्तान् स्तुतान् बान् भक्ष्यन्तान् चिदानुग्रहान् व्यप्रचिन्तान् महासुरान् रक्तादन्ता भविष्यन्ति दाढिमे कुष्मोपवा ततो मां देवता स्वर्गे मर्त्यलोके च मानवास्तुवन्तो व्याः दृश्यन्ति सततं रक्तदन्तिकां भूयश्च शतवार्षिक्या मनावृष्ट्या मनं वशे मुनिभिः संस्थिता भूमौ शम्भविष्यामि योनिजा तथा सतेन नेत्राणां रक्षिष्यन्ति यन्मुनिं कीर्तिष्यन्ति मनुजा सताक्षेमिति मां तथा ततो हिमखिलं लोकमात्मदेशमद्वै वरिष्यामि सुरासाके रावृष्टे प्राणधारके शाकाम्बरीति विख्यातं तदा यास्याम्यहं भुवि तथैव च वदिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि वक्ष्यिष्यामि मुनीनां त्राणकारणात् तदा मां मुनिः सर्वे तोष्यन्त्या नम्रमूर्तया देवी भीमादेवी विख्यातं तन्मे नाम भविष्यति यदा रुणाखस्त्रैलोक्य महावाद्यं करिष्यति तदाहं राम रूपं कृत्वा संख्ये षट्पदं त्रैलोक्यस्य तार्थाय वदिष्यामि महाश्वरं भ्रामरीति च मां लोकस्तदा स्तोष्यन्ति सर्वथा इत्यं यदा यदा वादा दानभूता भविष्यति तदा तदा तिर्याहं करिष्यामि संक्षेम ओम स्वस्ति मार्कण्डे पुराणे सामण्य देवी महात्मे द्वादशोऽश्वासि दुर्गार्पणमस्तु अथ द्वादशोऽश्वां दुं दुर्गाय नमः ध्यानम् विद्युद्दामशिमप्रभां मृगपते स्कन्दस्थितां हीषणां कन्या वेकरवालकेटवलसदस्ताविरासेवितां हस्ते चक्रगदाशिखेटविस्कां चापं गुणं तर्जिनीं बिभ्राणामनलातिमिकां शशिधरां दुर्गां त्रिनेत्रामजयं दिव्यवाचा एविस्तवेश्च मां नित्यं तोष्यते या शमयता तस्यां सकलां न बाधां नाशिष्यामि संशयम् मधुकैटवनाशं च महिषासुरघातनं कीर्तयिष्यन्ति एतद्वद्वदं शुम्भनिशुम्भयो अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतशा श्रोष्यन्ति च विभक्त्यां मम माहात्म्यमुत्तमं न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्था न चापदा भविष्यति न दारिद्र्यं न च वेष्टिवियोजनं शत्रुतो न भयं तस्या दस्युतो वा न राजता न सस्रा न तो योगात् कदाचित् संविविष्यति तस्मान् ममेतन् महात्म्यं पठितव्यं क्षमाहिते श्रोतव्यं च सदा भक्त्या परं स्वस्त्ययनं हि तत उपसर्गान् शेषान्तु महामारीसमधुमां तथा त्रिविधम् उत्पापतं महात्म्यं शनयेन मम यत्रेतत्
पठ्यते सम्यक् नित्यमायतने मम सदा न तद्विमुक्षामि सान्निध्यं तत्र मे स्थितं बलिप्रदाने पूजायां अग्निकार्ये महोत्सवे सर्वं ममे तच्चरित उच्चार्यं च जानता जानता वापि बलिपूजां तथा कृतां ते चिष्यामि हम प्रेता बहिनी होमं च भौमं तथा कृतं शरत्काले महापूजा क्रियते या च वार्षिके तस्यां ममेतन महात्म्यं श्रुत्वा शक्ति भक्तिशमन्विता सर्वा बाधा विनिर्मुक्तो दन्धानुसुतान्वितमनुष्यो मत्प्रसादेन भविष्यति न संशयः सत्त्वममेतन महात्म्यं तथा चोत्पत्त्या शुभा पराक्रमं च उद्देशो जायते निर्भया पुमान् ध्रुवाशंक्षमयान्ति कल्याणं चोपद्यते नित्याकुलं पुंसां महात्म्यं शृण्वतां शान्तिकर्मणि सर्वथा तथा दुःस्वप्नदर्शने ग्रहपीडासु चोग्रासु महात्म्यं शृणुयान् मम उपसर्गाश्रमं यान्ति ग्रहपीडासु दारुणा दुः स्वप्न च नवदृष्टिं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकं संघात वेदे चारणं मैत्रीकरणमुत्तमं दुर्वृत्तानां शेषाणां बलहानिकरं परं लक्ष्यो भूतपिशाचानां पठनादेव नाशनं शर्मं ममेतन् महात्म्यं मम सन्निधिकारकं पुष्पार्घधूपेश्च गन्धदीपेस्ततोत्तमे प्राणां भोजनैर्होमैर्प्रोक्षिणी ऐर्हर्निशम् अन्यश्च विविधैर्भोगे प्रदानैर्वस्त्रेण या प्रीतिर्मे क्रियते शास्मिन् सकृत्सुच्चरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तिनं मम युद्धेषु चरितं यन्मे दुष्टदैत्यनिबर्हणं तस्मिच्छतो वेरिकृतं भयं पुंसां न जायते युष्माभिः स्तुतयो याश्च यास्या ब्रह्मर्षिभिः कृता ब्रह्मणा च कृतास्तास्तु प्रयच्छन्ति शुभां मतिम् अरण्ये प्रान्तरे वापि दावाग्नि परिवारिता दस्युभिर्वा वृता शून्ये रहितो वा विशत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तभिः राज्ञा क्रुद्धेन चाज्ञाप्तो बद्धो वन्दगतोऽपि वा आघूर्णितो वातेन स्थिता पोते महार्णवे पपस्सु चापि शस्त्रेषु संग्रामे विसदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्दितोऽपि वा स्मरन् स्मरन् ममेतच्चरितं नरो मुञ्चेत सङ्कटात् मम प्रभावा सिंहाद्या जत्स्यवो वैरिणस्तथा दूरादेव पलायन्ते मरतश्चरितं मम दृश्रुवाच इत्युक्ता सा भगवती चण्डिका चण्डविक्रमा पश्यतामेव देवानां तत्रैवान्तरधीयता तेऽपि देवा निरातङ्काश्वादिकारान् यथा पुरा यज्ञभागभुजा सर्वे चक्रोर्विनिहतारया दैत्या च देव्या निहते शुम्भे देवरिपो युधे जगद्विंसति तस्मिन् महुग्रे तुल्यविक्रमे शुम्भे निशुम्भे च महावीर्य शेषापातालमायु एवं भगवती देवी शानित्यापि पुनः पुनः शम्भूया कृते भूपा जगतः परिपालनं तये तन्मूयते विश्वं शैव विश्वं प्रसूयते सा याचिता च विज्ञानं तुष्टा हृद्यं प्रियच्छति व्याप्तं तये तत् सकलं ब्रह्माण्डं मनुजेश्वरं महाकाल्या महाकाले महामारी स्वरूपया शैव काले महामारी शैव सृष्टिर्भवत्यजा स्थितिं करोति भूतानां शैव काले सनातनी भवकाले नृणां सेवा लक्ष्मीर्विद्याप्रदां गृहे सेवा भावे तथा लक्ष्मीविनाशायोपजायते स्तुता संपूजिता पुष्पधूपगन्धादिभिस्तथा ददाति वित्तं पुत्राशां मतिं धर्मे गतं शिवाम् ओम स्वस्ति मार्कण्डे पुराणे सामवेदो देवी महात्म्ये द्वादशोत्सव श्री दुर्गार्पणमस्तु त्रयोदशोऽस्यवाः ओम तं दुर्गाय नमः ध्यानम् ओम बालार्कमण्डलाभासां चतुर्बाहुं त्रिलोचनां आशाङ्कुशिवरावीते धारयन्तीं शिवां भजे ओम ऋषुवाच एतत्ते कथितं भूपा देवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी यदे ययेदं धार्यते जगत् विद्या तथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिना मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति च परे तामुपेहि महाराजा शरणं परमेश्वरीम् आराधिता शैव नृणां भोगस्वर्गापवर्गदा मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा सुरताशा नराधिपा प्रणिपत्य महाभागा क्रमशं संसितव्रतं निर्विण्णोतिमवत्तेन राज्यापहरणेन च जगाम सद्यस्तपसे स च वैश्यो महामुने सन्दर्शनार्थमम्बाय नदीपुलन संस्थिता स च वैश्यस्तपस्तेऽपि देवी सूक्तं परञ्जपन तौ तस्मिन् पुलने देव्या कृत्वा मूर्तिं महीमयीं हरिहणाचक्र तस्या पुष्पधूपाग्नितर्पणे निराहारौ यताहारौ तन्मनस्कौ समाहितौ ददतुस्तो बलं चैव निजगात्रास्य कुक्षितम् एवं क्षमाराधयतो श्री भूरिवर्षे यतात्मनो परितुष्टा जगद्धात्री प्रत्यक्षं प्राह चण्डिका देव्युवाच यत् प्रार्थ्यते त्वया भूपा त्वया चाकुलनन्दना मत तत्प्राप्यतां शर्मं परितुष्टा ददामि तत् मार्कण्डेय उवाच ततो बभ्रेण पौराज्या मविभ्रंशन्यजन्मनि अत्यैव चानुजं राज्यं हतशत्रुबलं बलात् शोभीशोऽपि वैश्यस्ततो ज्ञानं बभ्रेणर्वण्यमानशा ममेत्यहमिति प्राज्ञा शङ्गविच्युतिकारकं देव्युवाच स्वल्पेरहो भिन्नपते स्वं राज्यं प्राप्स्यते भवान्
हत्वा रिपून् स्खलितं तव तत्र भविष्यति। मृतस्य भूयाशं प्राप्य जन्मदेवादिविश्वता सावर्णिको नाम मनुर्भवान् भुवि भविष्यति। वैश्यवर्ये त्वया यश्च वरसुमन्तोऽभिवाञ्छिता तं प्रयच्छामि संसिद्धे तं ज्ञानं भविष्यति तं ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथाभिलषितं वरं बभूवान्तर्हिता सद्यो भक्त्या ताभ्यामभिष्टुता। एवं देव्या वरं लब्ध्वा सुरता क्षत्रियशवा सूर्याजन्मशमासाध्य सावरणर्भविता मनु। एवं देव्या वरं लब्ध्वा सुरता क्षत्रियशवा सूर्याजन्मसमाशा विद्या शावर्णर्भविता मनुः। क्लीं ओम सत्य श्री मार्कण्डेय पुराणे सामान्य देवी महात्म्ये सामान्य देवी महात्म्ये श्रोतवशीर्पुरे प्रधानं श्री दुर्गार्पणमस्तु। ओम अस्य श्री गणपतिर जयति। ओम श्री गणपतिर जयति। ओम अस्य श्री नवाण मंत्रस्य ब्रह्म विष्णु रुद्रस्य श्री गायत्री गणष्टुप छंदांशी श्री महाकाली महालक्ष्मी महासरस्वती देवता एम बीजम ह्रीं शक्ति क्लीं कीलकम श्री महाकाली महालक्ष्मी महासरस्वती प्रीत्यर्थे जपे विनियोगः। ब्रह्म विष्णु रुद्रशिभ्यो नमः शिरसि गायत्री गणष्टुप छंदुभ्यो नमः मुखे महाकाली महालक्ष्मी महासरस्वती देवताभ्यो नमः हृदि एम बीजाय नमः गुह्ये ह्रीं शक्तये नमः पादयो क्लीं कीलकाय नमः नाभय ओम ऐं ह्रीं क्लीं चामुण्डाय वचे इति मूलेन करो संशोध्य। ओम ऐं उष्टाभ्यां नमः ओम ह्रीं तर्जनीभ्यां नमः ओम क्लीं मध्यमाभ्यां नमः ओम चामुण्डायै अनामिकाभ्यां नमः ओम वच्चे कनिष्ठकाभ्यां नमः ओम ऐं ह्रीं क्लीं चामुण्डायै वच्चे करतलकरपृष्ठाभ्यां नमः ओम ऐं हृदयाय नमः ओम ह्रीं श्रीशे ओम ऐं हृदयाय नमः ओम ह्रीं श्रीशे स्वाहा ओम क्लीं शिखाय वषट् ओम चामुण्डाय कवचाय हुम ओम विच्चे नेत्रत्राय वौषट् ओम ऐं ह्रीं क्लीं चामुण्डाय वश्चास्त्राय फट् ओम ऐं नमः शिखायां ओम ह्रीं नमः दक्षिण नेत्रे ओम क्लीं नमः वाम नेत्रे ओम चाम नमः दक्षिण कर्णे ओम नमः वाम कर्णे ओम डाम नमः दक्षिण नासापटे ओम ऐं नमः वाम नासापटे ओम ऐं नमः मुखे चिम नमः गुह्ये हस्तो प्रक्षाल्यः। ओम ऐं प्राच्ये नमः ओम ऐं आग्नेये नमः ओम ह्रीं दक्षिणाय नमः ओम ह्रीं नृत्ये नमः ओम क्लीं प्रतीच्ये नमः ओम क्लीं वायव्ये नमः ओम चामुण्डाय उदिच्ये नमः ओम चामुण्डाय ईशान्ये नमः ओम ऐं ह्रीं क्लीं चामुण्डाय चूर्द्वाय नमः ओम ऐं ह्रीं क्लीं चामुण्डाय विच्चे भूम्ये नमः। खड्गं चक्रगदेषु चापपरिघान् शूलं भुसुण्डीं शिरा शङ्खं सन्ददतीं करस्वेनयनां सर्वाङ्गभूषावृतां नीलास्मद्युतिमाश्यपादतसकां शेवे महाकालिकां यामस्तौष्यपते हरौ कमलजौ हन्तुं मधुं कैटभम् अक्षस्रक्पर्शुं गदेषु कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्मजलजं घण्टां सुराभाजनं शूलं पास्य सुदर्शने च ददतीं हस्ते प्रसन्नाननां शेवे शैर्भमर्धनीमिहि महालक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुषायकं हस्ताब्जे ददती घनान्तविलस शीतांस्ततुल्यप्रभां गौरी देहिशमुद्भवां त्रिजगतामाधारभूतां पूर्वामत्र सरस्वती मनुभजे शुम्भादिदैत्यार्दिनीम्। ओम ह्रीं अक्षमालिकायै